नानारत्नविचित्रकं रमणीकं सिंहासनं कल्पितं स्नानं जाह्नवीवारिणां गणपते पीताम्बरं गृह्यताम् कंठे मौक्तिकमालिका श्रुतियुगे द्वेधारिते कुण्डले नानारत्नविराजितो रविविभायुक्तः किरीटशिरे बाले चर्चितकेशरं मृगमदामोदाङ्कितं चन्दनं नानावृक्षसमुद्भवं सुकुसुमं मान्दारदुर्वाशमीः गुग्गोलोद्भवधूपकं विरचितं दीपं त्वदग्रे स्थितम् भक्षं मोदकसंयुतं गणपते क्षीरोदनं गृह्यताम् ताम्बूलं मनसा मया विरचितं जम्बूफलं दक्षिणाम् साष्टाङ्गं प्रणतोऽस्मि ते मम कृतां पूजां ग्रहण प्रभो मे कामः सततं तवार्चनविधौ बुद्धिस्तवालिङ्गने स्वेच्छा ते मुखदर्शने गणपते भक्तिस्तु पादाम्बुजे माता गणेशश्च पिता गणेशो भ्राता गणेशश्च सखा गणेशः विद्या गणेशो द्रविणं गणेशः स्वामी गणेशः शरणं गणेशः इतो गणेशः परतो गणेशो यतो यतो याति यामि ततो गणेशः गणेशदेवाद परं न किञ्चित् तस्मात् गणेशं शरणं प्रपद्ये मंगलमूर्ते मोरया।